ॐ सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। श्रीकृष्णाय वयं नुमः। अथ श्रीमद्भागवत महापुराणे अथ श्रीमद्भागवत माहात्म्ये अथ षष्ठोऽध्याय। कुमारा ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैर्वसुभिश्चैव प्रायः साध्यो विधिस्मृतः। दैवज्ञं तु समाहूय मुहूर्तं पृच्छयत्नतः विवाहे सा यादृशं वित्तं तादृशं परिकल्पयेत्। नवस्य आश्विनोर्जौ च मार्गशीर्षशुचिर्नभाः एते मासाः कथारम्भे श्रोतॄणां मोक्षसूचकाः। मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेतरे तत्र कर्तव्याः सोद्यमाश्च ये। देशे देशे तथा शेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः। दूरे हरिकथा केचिद्दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत्। देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितं। सतां समाजो भविता सप्तरात्रां सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति। श्रीभागवत पीयूषपानाय रसलम्पटाः भवन्तश्च तथा शीघ्रं मायात प्रेम तत्पराः। नावकाश कदाचिच्छेद्दिनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्तरैव सुदुर्लभः। एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं। शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अर्वाक् पञ्चाहतो यत्नादास्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपः प्रोच्चे कदलीखण्डमण्डितः फलपुष्पदलैर्विश्ववितानेन विराजितः। चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीयाः सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीया प्रबोध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यमासनं परिकल्पयेत्। उदङ्मुखो भवेद्वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेद्वक्ता श्रोता चोदङ्मुखस्तदा। अथवा पूर्वदिग्गेया पूज्यपूजकमध्यतः श्रोतॄणामागमे प्रोक्ता देशकालादिकोविदैः। विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलो धीरो वक्ता कार्योतिनिस्पृहः। अनेकधर्म विभ्रान्ता स्त्रीणा पाखण्डवादिनः सुखशास्त्रकथोच्चारे त्याज्यास्ते यदि पंडिताः। वक्तु पार्श्वे सहायार्थं मन्यस्थाप्यस्तथाविधः पंडिता संशयच्छेत्ता लोकबोधनतत्परः। वक्त्राक्षौरं प्रकर्तव्यं दिनादर्वाक्प्रताप्तये अरुणोदयशौ निर्वर्त्य शौचं स्नानं समाचरेत्। नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथाविघ्नविघाताय गणनाथं प्रपूजयेत्। पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत्। मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा। कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात्। प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत्। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मोहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता। ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत्। स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा। श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव।
एवं दीनवच प्रोच्य वक्तारं चाथ पूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत्। शुकरूप प्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मद्ज्ञानं विनाशय। तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि। वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तेर्हरेर्जाप्यं द्वादशाक्षरविद्यया। ब्राह्मणान् वैष्णवाश्चान्यास्तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञ स्वयमासनमाविशेत्। लोकवित्तधनागार पुत्रचिन्तां व्युदस्य च कथाचित्ता शुद्धमती सलभेत् फलमुत्तमम्। आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमताः। कथाविराम कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवस्तदा। मलमूत्रजयार्थं हि लघ्वाहारः सुखावह हविष्यान्नेन कर्तव्यो एकवारं कथार्थिना। उपोष्य सप्तरात्रं वै शक्तिच्छृणुयात्तदा। घृतपानं पयापानं कृत्वा वै शृणुयात् सुखं। फलाहारेण वा भाव्यं एकभुक्तेन वा पुनः सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत्। भोजनं तु वरं मन्ये कथाश्रवणाकारकं नोपवासो वरः प्रोक्तः कथाविघ्नकरो यदि। सप्ताहव्रतीनां पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानाम् अधिकारः कथाश्रवे। ब्रह्मचर्यमदःसुप्तिः पत्रावल्यां च भोजनं कथासमाप्तौ भुक्तिं च कुर्यान्नित्यं कथाप्रति। द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं दह्या नित्यं कथाप्रति। कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूर्येच्च कथाप्रति। वैदवैष्णवविप्राणां गुरुगोव्रतीनां तथा स्त्रीराजमहतां निन्दां वर्जयेद्य कथाप्रति। रजस्वलान्त्यजम्लेच्छपतिव्रात्यकैस्तदा द्विड्वेदबाह्यैश्च न वदेद्य कथाप्रति। सत्यं शौचं दयां मौनमार्जवं विनयं तथा उदारमानसं तद्वदेवं कुर्यात् कथाप्रति। दरिद्रश्च क्षयरोगी निर्भाग्यपापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम्। अपुष्पा काकबन्ध्या च बन्ध्या या च मृतार्भगा स्रवद्गर्भा च या नारी तथा तया श्राव्या प्रयत्नतः। एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा। एवं कृत्वा व्रतविधिमुद्यापनमथाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः। अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणे नैव पूतास्ते निष्कामा वैष्णवा यतः। एवं नगाः यज्ञस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्यातिभक्तिदा। प्रसादतुलसीमाला श्रोतृभ्यश्चाथ दीयतां मृदङ्गाताललितं कर्तव्यं कीर्तनं ततः। जयशब्दं नमशब्दं शङ्खशब्दं चकारेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयताम्। विरक्तश्चेत् भवेत् श्रोता गीतावाच्या परे हनि। गृहस्थश्चेत्तदा होमः कर्तव्यः कर्मशान्तये। प्रतिश्लोकं तु जुहुयात् विधिना दशमस्य च पायसं मधुसर्पैश्च तिलान्नादिकसंयुतम्। अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः। होमाशक्तौ बुधो होम्यं दद्यात् तत्फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयोः। दोषयोः प्रशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यत्। द्वादश ब्राह्मणान् पश्चात् भोजयेन्मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे। शक्तोपलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं। सम्पूज्यावाहनाद्यैस्तदुपचारे सदक्षिणं वस्त्रभूषणगन्धाद्यै पूजितायातात्मने। आचार्याय सुधीर्दत्त्वा मुक्तः स्याद्भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे। फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः। कुमारा ऊचुः इति ते कथितं सर्वं किं भूय श्रोतुमिच्छसि
श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते। सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यं भुक्तिमुक्तिफलप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथाविधि ततो देवं तुष्टुः पुरुषोत्तमं। तदन्ते ज्ञानवैराग्यभक्तीनां पुष्टिताः प्ररा तारुण्यं परमां च भूत् सर्वभूतमनोहरं। नारदश्च कृतार्थो भूत् सिद्धे स्वीये मनोरथे पुलकीकृत सर्वांगं परमानन्दसंभृतः। एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः। नारद उवाच धन्योऽस्म्यनुग्रहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः। श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते। सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा। तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः। दृष्ट्वा सदस्या परमोरुतेजसं सद्य समुत्थाय ददुर्महासनं प्रीत्या सुरर्षिस्तमपूजयत्सुखं स्थितो वदत्सन् शृणुतामलां गिरिम्। श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं सुखं खादमृताद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। धर्मप्रोज्झितकेतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतिभिः शुश्रूषुभिस्तत्क्षणात्। श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्यमेवमलं ज्ञानं परं गीयते। यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छ्रवणन् प्रवटन् विचारणपरो भक्त्या विमुच्येन्नरः। स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मामुञ्चत कर्हिचित्। सूत उवाच एवं ब्रुवाणे सति बादरायणं मध्ये सभायां हरिराविरासीत् प्रह्लादबल्योद्धव फाल्गुनादिभिर्वृतासुरर्षिस्तमपूजयच्च दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा। भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्तालधारी तरलगतितया चोद्धवः कांस्यधारी वीणाधारी सुरर्षिस्वरकुशलतया रागकर्तार्जुनोऽभूत्। इन्द्रो वादयन् मृदङ्ग जय जय सुकरा कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव। ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवसुतेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिप्रसन्नोऽपि वचो ब्रवीत्। मत्तो वरं भावभृताद्वृणोध्वं प्रीतः कथाकीर्तनतोऽस्मि साम्प्रतं। श्रुत्वेति तद्वाक्यमति प्रसन्ना प्रेमाद्रचित्ता हरिमुचिरेते। नगाः गाथासु च सर्वभक्ते रेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयस्तथेति चोक्त्वान्तरधीयताच्युत। ततो
चरणेषु नारदस्तथा शुकादीनपि तापसांश्च अथ प्रहृष्टा परिनष्टमोहा सर्वे अयुपीतकथामृतास्ते भक्तिसुताभ्यां संरक्षिता सा शास्त्रे स्वकीयेऽपि तदा शुकेन अतो हरिर्भागवतस्य सेवना चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धो परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा ब्राह्मेश्चिन्दे मे संशयं किमं। सूत उवाच आकृष्णनिर्गमात्स्त्रिंशद्वर्षाधिकगते कलौ नवमी तु नमस्ये च कथारम्भं सुकोकरोत्। परीक्षे श्रवणात् ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत्कथां तस्मादपि कलौ प्राप्ते त्रिंशद्वर्षगते सति ऊचुरुर्जे स्थिते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत् पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्ति कहेतुमिह भक्तिविलासकारी सन्तः कथानकमिदं पिबदादरेण लोके हि तीर्थे परिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथा सुमत्तान् प्रभुरहमन्यनृणां न वैष्णवानाम् असारे संसारे विषय विषसंगाकुलधिय क्षणार्धं क्षेमार्थं पिबत सुखगाथा तुलसुधाम् किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सितकथे परीक्षित साक्षीय श्रवणगतमुक्त्युक्तिकथने रसप्रवाह संस्थेन श्रीशुकेनेरिता कथा कंठे संबध्यते येन स वैकुंठ प्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथातो निर्मलं नास्ति किञ्चित् पिब परशुकहेतुर्द्वादशस्कन्धसारम् एतां यो निततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते याथार्थ्यान्न हि भुवने किमप्यसाध्यम्। स्वस्ति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये श्रवणविधि कथनं नाम षष्ठोत्सवः इति श्रीमद्भागवत महात्म्यं समाप्तमिदं। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्।